अंतरी सर्वपापाग्नः प्रणतोऽस्मि दिवाकरः आउ दिव्यः शङ्खं तुषारं किरोदाहरणवसम्भवं नमामि सतिनं भक्त्या शम्भोहरं कुटभूषणम् ओम धरणी गर्भसम्भूतः विद्युतपुञ्जसमप्रभं कुमारः सकतिहस्तञ्च लोहितां नमाम्यहं प्रियङ्गुः कलिकाः श्यामां रूपेणां प्रतिमन्बुधं सौम्यः सर्वगुणेपेतं नमामि सतिनं सुतं देवकतानां ऋषीणां च गुरुकर्णकः सनिभं जगतवन्द्य त्रिलोक्यं सह गृहस्पतिः प्रणमाम्यहं हिमः कुन्दमृणालाभं दैतानां परमः गुरो सर्वः शास्त्रः प्रवक्तारः भार्गवो प्रणमाम्यहं नीलाखण्डनचय प्रख्यं रवि सुनुमाग्रहं छायाया गर्भसम्भूतं वन्दे वक्त्याः शनिश्चरः अर्धकायो महागरं चन्द्रादित्य विमर्दकं सिंहिकाया सुतं रुद्रः तं राघो प्रणमाम्यहं ओं पल्लाळः धूमसङ्कासं ताराग्रह विमर्दकं रुद्रः रुद्रमात्मकं क्रूरः त्वं केतुः प्रणमाम्यहं त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव वेद्या द्रविणं त्वमेव सर्व मम देव कर्पूर गौराङ्ग करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि नागस्य गोत्राणां श्रीमान् श्रीप्रमोदवीरगुणमस्य तद्भार्यायां ज्योत्स्नाहरणि देव्याः तस्य जातः पुत्रः ज्योतिप्रकाशवीरगुणस्य तस्य जन्मानि परः जन्मानि मानः दिक्वादिक कायिकः वाचालिक सांसारिक सर्वदोष निवारणार्थे सकल दुरितक्षयकारणार्थे सर्वः ग्रहरिष्टखण्डनार्थे आदित्यादि नवग्रहभ्यो तस्य कालसर्पः निवारणार्थे जलेश्वराय लिंग समीपे तव चरणारविन्दे इदं मंत्रः पुष्पं ध्यानपुष्पं समर्पयामि नमो नमः मुंडिया मारियो नमो जगद्दिताय कृष्णाय गोविंदाय नमो नमः हरि ओम।